एकमास्मदीय परमाचार्यानशेषान् गुरून् श्रीमाल्लक्ष्मणयोगि पुङ्गवमः पूर्णो मुनिम्यामुनम् रामं पद्मविलोचनं मुनिवरं नाथं सकलेशिनं सेने संश्रियमिन्दिरा सहचरं नारायणं संश्रये स्तनाभरणं तेज श्रीरङ्गे स्वयमाश्रये श्रीरङ्गनायके यद्भुविभ्रमवेदत रङ्गचन्द्रमसमिन्दिरया विहरतुं विनाशविसचिदचिन्नयनाधिकार माता पिता युवतया स्तनया विभूति सर्वं यदेव नियमेन मदन्वयानाम् आद्यस्य न कुलपतेर्वकुलाभिरामं श्रीमातदाङ्घ्रियुगलं प्रणमामि मूर्ध्ना चिन्ताद्भुता क्लिष्टा ज्ञानवैराग्यराशै गाथा भगवद्भक्तिसिन्धवे पङ्कजनेत्राय नाथ श्रीपादपङ्कजे सर्वभराय अस्मात् कुलनाथाय धीमते आयाततो यामुनमात्मदासमलरकपत्रार्पणनिश्चयेन कीर्तवानाशितयौवराजं नमामि तं रामममेय सत्त्वम् पदाम्भोरुह ध्याना विध्वस्ताशेषकल्मषा वस्तुतामुपयातोऽहं यमुनेयं नमामि तं कमलापतिकल्याणा गुणामृतनिसेवया पूर्णकामाय सततं पूर्णाय पते नमः नित्यमच्युतपदाम्बुजयुग्मरुग्म व्यामोहतस्तदितराणि तृणाय मेने गुरुर्भगवतोऽस्य दयैकसिन्धो रामानुजस्य चरणौ शरणं प्रपदे रामानुजपदच्छाया गोविन्दाह्वानपायिनी पराशरभट्टार्य श्रीरङ्गीश पुरोहितः वेदान्त वेद्याय जगन्मङ्गलहेतवे वेदान्त वेदामृतवारिरासे वेदान्त सारामृतपूरमग्र्यम् आदाय वर्षन्तमहं प्रपदे कारुण्यपूर्णं कलिवैरिदासम् श्रीकृष्णपादपादाब्जे नमामि शिरसा सदा यत्प्रसादप्रभावेन सर्वसिद्धिरगुन्मम लोकाचार्याय गुरवे कृष्णपादस्य सूनवे संसारभोगिसन्धाष्ट जीव जीवातले नमः श्रीशैलनाथाय कुन्तीनगरजन्मने साधलब्धपरमं प्राप्तकैङ्करसारिणे श्रीशैलेशदया पात्रं धीभक्त्यादिगुणाणवम् रतीन्द्रप्रवरं वन्दे रम्यजामातरं मुने वेदान्तदेशिककटाक्ष विवृद्धबोधं कान्तोपयन्त्रियमिन करुणैकपात्रं वासनवायनवाद्यगुणैरुपेतं भक्त्या भजामि वरवादिभयङ्कराय श्रीरम्यावरयोगीन्द्र श्रीपादाब्जमधुव्रतं श्रीवादिभयग्रसोनो श्रीनिवासगुरुं भजे श्रीमदवादिभयङ्करार्यतनयं तदपादपद्माश्रितं स्वान्तं कान्तवराभिधानयमिनां कारुण्यसद्भाजनं श्रीवासनयभूषणं श्रीतनिधिं वात्सल्यरत्नाकरं वन्दे श्रीमदनन्तदेशिकवरं वेदान्तविद्यानिधिं वरवादिभयङ्करार्यपादप्रवणं तत्तनयं प्रवृद्धबोधम् अविरामवराविदं प्रपन्ने वरदामातृमुनीन्द्रवादैवं शिवादिभयकृत्पौत्रं तत्पादाब्जैकधारकम् अनन्तायपुत्रं रामनाथं गुरुं भजे समबोधुदारमहिमानन्तार्यवर्यसतां सम्पूज्य प्रतिवादिविकरगुरुर्यत्ततो महान् परमापमानतनिधि श्रीवेङ्कटधीश्वर सेवे सौम्यवराविदं। गुरुवरं तं वासरं विद्यया। हिमतवादिवसिंहार्य वंशोद्भवं रुचिरदा मातृसूनुं महान्तं वरं। सगुणरामं गायं पदवासिकं वरदनारायणं मदनं संश्रये। वरदार्य गुरुपुत्रं तत्पादाब्जैकधारकं वेदान्ताचार्यतनयं वेदान्तद्वयपारगं श्रीसौम्यवराचार्यं श्रेयसामिवाश्रये। नियमान्तगुरुपुत्रं वत्सान्वय विभूषणं वरदार्यकृपापात्रं वरदार्यहरं भजे। कार्तिहराचार्यतनयं विनयोज्ज्वलं रम्योपयन्ति साक्षात्रं वन्दे वेदान्तदेशिकं। वेदान्तार्यतनो भवं वरदगुरुवाप्तागमान्तद्वयं श्रीवासानयारनायकमणिं शिष्यौघसञ्जीवनं। शान्ते शान्ति विराक्ति भक्ति सदा ज्ञानक्रियाभास्वरं वन्दे अम्बरधार्यदेशिकवरं वात्सल्यवरानिधे। वरदार्य गुरुपुत्रं तत्पादाब्जैकधारकं वेदान्तद्वयनिष्णातं वेदान्तमहं भजे। वेङ्कटार्य गुरुपुत्रं तत्पादाब्जसमाश्रयं वेदान्ताद्वयसारज्ञं वन्दे श्रीरङ्गदेशिकं। शिवासवं सकलसोदधिपूर्णचन्द्रं श्रीरङ्गराजतनयं रमणीयशीलं। तस्मादवाप्तनिगमान्तयुगार्थसारं श्रीश्रीनिवास गुरुशेखरमाश्रयामः। शिवादिभिकीर्तुलवारिराशि निषादिनाथं कलयामि नित्यं। श्री श्रीनिवासाय पदार्थभिङ्गमनन्तवर्यं तनयं तदीयं। नित्यं तनन्तगुरुवर्यतनूजरत्नं श्री श्रीनिवासपदपङ्कजचञ्चरीकं। श्रीवेङ्कटार्य गुरुसाधिततत्त्वबोधं श्री श्रीनिवास गुरुवर्यमहं प्रपदे। वत्सवं साम्बुधिपूर्णचन्द्रं श्री श्रीनिवासार्य गुरुस्तनूजं। तत्प्राप्तवेदान्तयुगार्थसारम् अनन्तवर्यं प्रणमामि नित्यं। वन्दे श्रीमदनन्तदेशिकदया प्राप्तागमान्तद्वयं श्रीवाग्भूषणभावबोधतदनु स्थानादिदत्तादरं। श्रीवासान्यदुग्धवारिविमुदां सन्ध्यादिरत्नाकरं स्वाङ्ग्रे द्वन्द्वसमाश्रितासि सुलभां वेदान्तवर्यानिदम्। वेदान्तयोग्मनिपुणं परवादिवेकि वेदान्तनाम गुरुपुङ्गवपादभक्तं। श्री श्रीनिवास गुरुमाश्रितपारिजातं जयानन्द गुरुवार्यपदे विषेकम्। श्रीवत्सवं सकलसोदधिपूर्णचन्द्रं श्री श्रीनिवास गुरुवर्य कृपैकपात्रं। शान्तारसगुणनिधिं परमार्थनीशं रामानुजार्यमनिशं चिन्तयामि। श्रीवत्सवं सकलसोदधिपूर्णचन्द्रं श्री श्रीनिवास गुरुवर्य कृपैकपात्रं। रामानुजार्यतनयं विनयाभिरामं श्रीकृष्णदेशिकमहं प्रणतोऽस्मि नित्यम्। श्रीवत्सवं सकलसोदधिपूर्णचन्द्रं श्रीकृष्णसूरिपदपङ्कजभृङ्गराजं। श्रीरङ्गवेङ्कटगुरोत्तमदाब्दबोधं भक्त्या गुरुवर्यमनन्तसूरिं। यतिपतिपदभृङ्गं कौशिकाब्धिसचन्द्रं सठरिपुमदसक्तं वादिसिंहार्यभक्तं। कमलनयनमार्यानन्तवर्यैकशिष्यं सकलबुधवरेशां योगिराजं भजामि। कौरिण्यवंशपयसां निधिपूर्णचन्द्रं श्रीयोगिराजकमलाख्यपदाब्जभृङ्गं। श्रीवाग्विवेकरगुरो करुणैकपात्रं श्रीकेशवं गुरुवरं सततं नमामि। कौरिण्यगोत्रवरवारिधिपूर्णचन्द्रं पद्माक्षयोगिचरणासनसक्तचित्तं। स्वासाय देववचनामृतपानतोषं नारायणं गुरुवरं शरणं प्रपद्ये। लक्ष्मी ससठारि नाटयतिराट् गोविन्दपाद। पदानुगं नित्यं जातरा सततविमलं मोक्षप्रदं सौष्ठवं श्रीयोगी कमलार्यदेशिकदया दीक्षादिशोभायुतं नित्यं श्री उपमान्यगोत्रमनगं श्रीवासुदेवं भजे। गोत्रवरवारिधि पूर्णचन्द्रं श्रीवादिविकरमुनीन्द्रपदाब्जभृङ्गं श्रीयोगिराजकमलाक्षपदाश्रितं तं श्रीमत्पराङ्कुशगुरुं प्रणतोऽस्मि नित्यं। श्रीवात्सवं सकलसोदधि पूर्णचन्द्रं पद्माक्षयोगिचरणाम्बुजचञ्चरीकं स्वाचार्यलब्धगुणगौरवभूषिताङ्गं गोविन्ददेशिकमां शरणं प्रपद्ये। श्रीमद्भागवताविदं गुरुवरं पद्माक्षपादाश्रितं श्रीमात्रिकृतकौशिकान्वयनिधौ जातं सुविद्यान्वितं श्रीमाकेशवदेशिकादधिगते गुरुवासने पूजितं वन्दे श्रीप्रतिभाविकरगुरो पादाब्जसेवारतं। श्रीनारायणपुत्ररत्नममलं पद्माक्षपादाश्रितं सम्पूज्य त्रिकुलोत्तमेषु जनितं श्रीवादिसिंहानुगं श्रीमाकोविद श्रीपराङ्कुशयते सप्रातशिक्षादिकं सीतां केशवदेशिकगुरुपदे तं केशवार्यं भजे। श्रीलक्ष्मीनाथयति शेखरयोगिभक्तं श्रीवासुदेव कृपया प्रससङ्कचक्रं सौम्यं सुशान्तकृतकौशिकगोत्रजातं दामोदरार्यमनघं गुरुमाश्रयामः। कौडिन्यवंशकुलभूषणसचरित्रं श्रीयोगिराजगुरुवर्यपदाब्जभृङ्गं श्रीवासुदेव गुरुवर्य कृपा प्रसादात् प्राप्तं भगेन्द्र गुरुवर्य पदं भजामि। पूजातिवंशकुलभूषणसचरित्रं श्रीश्रीनिवास गुरुवर्य कृपैकपात्रं गोविन्ददेशिकदयातसमासबोधं श्रीमासुदर्शन गुरुं शरणं प्रपद्ये। श्रीयोगिराजकमलाख्य कृपैकपात्रं श्रीकेशवार्य कृपया तरास्य बोधं श्रीवादिविकरमुनीन्द्रपदाब्जभृङ्गं श्रीचक्रपाणिगुरुकाश्यपरात्ममीडे। श्रीचक्रपाणिगुरुकाश्यपरात्ममीडे। श्रीमते रामानुजाय नमः। गुरवे नमः। यत्पदाम्बुरुहाध्याना विध्वस्तासै सकल्मषा शान्तास्ते पुरुषोत्तम फणिपति शय्यासनं बाणं वेदात्मा विहगेश्वरो यवनिका माया जगन्मोहिनी नामते भगवते ब्रूम कथं त्वां वयं यस्यास्ति महिमानमात्मनैव तद्वल्लभोऽपि प्रभो नालं मातुमियतया निरवधिं नित्यानुकूलं सता तं त्वां दासयति प्रपन्न इति च स्तोष्याम्यहं निर्भयो लोकैकेशविलोकनाथ दयिते दन्ते दयन्ते विदम्। ईश त्वत्करुणा निरीक्षणसुधा सन्दुक्षणा द्रक्ष्यते नष्टं प्राक्कदलाभता त्रिभुवनं सम्प्रत्यनन्तोदयं श्रेयो नय्यरविन्दलोचनमना कान्ताप्रसादादिते संश्रीतक्षरवैष्णवादस्मिणं सम्भाव्यते कारिते। शान्तानन्तमहाविभूति परमं यद् ब्रह्मरूपं हरे मूर्तं ब्रह्म ततोऽपि यत्प्रियतरं रूपं यदा चद्भुतं यान्यानि यथा सुखं विहरतो रूपाणि सर्वाणि न्यायो शैरनुरूपरूपविभवैर्गाढोपगूढानि ते। आकारात्रयसम्पन्नामरविन्दनिवासिनीं शेषजगदीशित्रीं वन्दे वरदवल्लभां। सारयन्य यत् सर्वेषां त्रय्यन्तार्थं सुदुर्ग्रहम्। नमो नमो यामुनाय यामुनाय नमो नमः। नमो यामुनाय यामुनाय नमो नमः। नमो यामुनपादाब्ज रेणुभिः पावितात्मने विदिताखिलविद्याय गुरवे विदितात्मने। नमो चिन्त्याद्भुता क्लिष्टा ज्ञानवैराग्यराशये अनन्ताय मुनये सादा भगवद्भक्तिसिन्धवे। तस्मै नमो मधुचिदङ्घ्रिसरोजतत्त्व ज्ञानानुरागमहिमातिशयान्तसीम्ने। नाथाय नाथमुनये प्रपरत्वचापि नित्यं यदीयचरणौ शरणं मदीयम्। भूयो नमो परिमिताच्युतभक्तितत्त्व ज्ञानामृताब्धिपरिवासुभैरवचोभि। लोके वतेन परमार्थसमग्रभक्ति योगाय नाथमुनये यमिनां वराय। तेन याचिदचिदीश्वर तत्स्वभाव भोगापवर्गतदुपाय गतिरुदारः। सन्दर्शय।